లోకపంచశతిలో ఆర్యాశతకం. బిందుత్రికోణవసుకోణదసారయుగ్మా మన్వస్త్రనాఘధర శంకర షోడచారం వృత్తత్రయంచ ధరణీ సదనం త్రయంచ శ్రీచక్రరాజముదితం పరదేవతాయా. జయ జయ జగదంబ శివే జయ జయ కామాక్షి జయ జయాద్రిసుతే జయ జయ మహేశదయితే జయ జయ చిద్గగన కౌముదీధారే జయ జయ జగదంబ శివే జయ జయ కామాక్షి. కారణపరచిద్రూపా కాంచీపురసీమ్ని కామపీఠగతా కాచన విహరతి కరుణా కాశ్మీరస్తబక కోమలాంగలతా కంచన కాంచీనిలయం करधृतकोदण्डबाणश्रुणिपासं कठिनास्तरभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुखाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमाच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौमसर्वस्वम् पञ्चसरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसीम्नि कुमारी काचन मोहयति कामजेतारं परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौळे ऐकात्म्या प्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरम् ऐदम्पर्यं च कास्ति निगमानां श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकितभुवनभूमानम् आदृतकाञ्चीनिलयाम् आद्यामारूढयौवनाटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरा शृङ्गारितमाश्रयामि मध्यगतं गङ्गाधरपरतन्त्रं शृङ्गार अद्वैततन्त्रसिद्धान्तम् जय जय जगदम्ब शिवे जय जय कामाक्षी. काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केळीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानां
अमृतरुमूलवसते आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यमन्तरवलम्बे अधिकाञ्ची परमयोगिभिः आदिमपरपीठसीम्निदृश्येन अनुबद्धं मम मानसम् अरुणिमसर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहम् अङ्कुरितो रोजकङ्कणश्लेषैः अधिकाञ्ची नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालां मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्चिमनो मे मनसि च साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीं इन्दुमयीं अम्बा अनुकम्पमादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्तिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्थरहसिते साता मध्ये च वाङ्मनोतीत सीतालोचनपाते स्फीताकुचसीनिशाश्वती माता जय जय जगदम्ब शिवे जय जय कामाक्षी पुरतः कदानुकरवै पुरवैरिविमर्दपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्यसरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमदनं पुलकनिच्चुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायां तरुणिमसर्वस्वमाद्यमद्राक्षं पौष्टिककर्मविपाकं पौष्पसरं सविधसीम्निकम्पायाः अद्राक्षमातयौवनम् अभ्युदयं कञ्चिदर्धशशिमौळेः संसृतकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रदुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्यभेदमाकलये उररीकृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलसीम् उत्सवलहरीमुपास्महे शम्भो येन शिशुदीर्घलोचनं येन परिपन्थि सन्ततं भजताम् एकाम्रनाथजीवितं
एवं पददूरमेकमवलम्बे स्वयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुः वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषी काञ्चिदेशे कुमुदतपोराशिपाकशेखरिते कुरुते मनोविहारं कुलगिरिपरिबृढकुलैकमणिदीपे जय जय जगदम्ब शिवे जय जय कामाक्षी। वीक्षे महिकाञ्चीपुरे विपुलस्तनकलशगरिमपरवसितं विद्रुमसहचरदेहं विभ्रमसमवायसारसन्नाहं कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसारसंरम्भं कूट्मलितकुचकिशोरैः कुर्वाणैः काञ्चिदेशसौहार्दं कुङ्कुमसोणैर्निचितं कुशलपदं शम्भुसुकृतसंभारैः अङ्कितकचेन केनचित् अन्धं करणौषधेन कमलानाम् अन्तःपुरेण शम्भोरलङ्क्रिया कापि कल्प्यते काञ्च्याम् उररीकरोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनम् उर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपते आलोके महिकोमलम् आगमसंलापसारयाथार्थ्यम् पुञ्जितकरुणमुदञ्चित सिञ्जितमणिकाञ्चि किमपि काञ्चीपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनं लोलहृदयोऽस्मि शम्भोर्लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायां मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यं वदनारविन्दवक्षो वामाङ्कतटीव संवदीभूता पुरुषात्रितये त्रेधा पुरन्ध्रीरूपा त्वमेव कामाक्षी जय जय जगदम्ब शिवे जय जय कामाक्षी। बाधाकरीं भवाब्धे आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तः शशधरा कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठिनिलयां वलयाङ्कसुन्दरीम् अम्बां सर्वादिपरमसाधका गुर्वानीताय कामापीठजुषे सर्वाकृतये सोणिमा गर्वायास्मै समर्प्यते हृदयं
समया सान्ध्यमयूखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किं नु तादात्म्यम् जन्तोस्तव पदपूजना सन्तोषतरङ्गितस्य कामाक्षी बन्धो यति भवति पुनः सिन्धोरम्भस्सु बम्भ्रमीति शिला कुण्डलिकुमारि कुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृतिः अचिदाकृतिरपि चिदाकृतिर्मातः अनहन्ता त्वमहन्ता भ्रमयसि कामाक्षि शाश्वती विश्वं शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षितः पुरुषा विपिनं भवनममित्रं मित्रं लोष्टं च युवती बिम्बोष्टं कामपरिपन्थि कामिनी कामेश्वरी कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटि कामाक्षी मध्ये हृदयं मध्ये निटिलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुका चन्द्रसमाभां नमामि कामाक्षी जय जय जगदम्ब शिवे जय जय कामाक्षी अधिकाञ्चि केळिलोलै अखिलागमायन्त्रमन्त्रतन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी सम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवाक्षपीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधिशिराम् ऐक्षिषि पाशाङ्कुशधरा हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्ची निगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गी आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्यां मुकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यक्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोर्वञ्चनवैदग्ध्यमूलमवलम्बे परिणतवतीं चतुर्धां पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पितपदशिल्पां
तां नमामि कामाक्षीम् आदिक्षन्मम गुरुराड् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगतां जय जय जगदम्ब शिवे जय जय कामाक्षी तुष्यामि हर्षितस्मरसासनया काञ्चीपुरीकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवती कम्पायां क्षेमवती यति मनस्सु भूमवती सामवती नित्यगिरां सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन केलितेनान्तः कुलदैवतेन महता कुट्मलमुद्रां धुनोतु नः प्रतिभा यूनाकेनापि मिलद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत्कोशगृहं भाति काञ्चिदेशगतं स्थापितमस्मिन् कथमपि गोपितमन्तर्मया मनोरत्नं दग्धषडध्वारण्यं दरदलितकुसुम्भसम्भृतारुण्यं कलये तव तारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चीवर्तमानाम् अतुलां करवाणि पारणामाक्ष्णो आनन्दपाकभेदाम् अरुणिमपरिणामगर्वपल्लवितां बाणशृणिपाशकार्मुका पाणिममुं कमपि कामपीठगतम् येन धरकोणचूडं सोणिमपरिपाकभेदमाकलये किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी संवादकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदा शिवमये परशिवमय ललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षी नाम किमपि मम भाग्यम् जय जय जगदम्ब शिवे जय जय कामाक्षी रक्षोऽस्मि कामपीठीलासिकया घनकृपाम्बुरासिकया श्रुतियुवति कुन्तली मणिमालिकया तुहिनशैलबालिकया लीये पुरहराजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतातिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्ध्निस्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्ममसि मुमुदिशास्माकं वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यदिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमधनपुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी
मनसि मम कामकोटि विहरतु करुणाविपाकपरिपाटी कुटिलं चटुलं पृथुलं मृदुलं कचनयनजघनचरणेषु अवलोकितमवलम्बितम् अधिकं पातटममेयमस्माभिः प्रत्यन्मुख्या दृष्ट्या प्रसाददीपाङ्कुरेण कामाक्ष्याः पश्यामि निस्तुलमहो पचेळिमं कमपि परशिवोल्लासम् विद्ये विधातृविषये कात्यायनी काली कामकोटिकले भारती भैरवी भद्रे साकिनी साम्भवी शिवे स्तुवे भवती मालिनी महेशचालिनी काञ्चीखेलिनी विपक्षकालिनी ते शूलिनी विद्रुमशालिनी सुरजनपालिनी कपालिनी नमोऽस्तु देशिक इति किं शङ्के तत्तादृक्तवनु तरुणिमोन्मेषः कामाक्षी शूलपाणे कामागमसमयतन्त्रदीक्षायां जय जय जगदम्ब शिवे जय जय कामाक्षी वेदण्डकुम्भडम्बरा वैतण्डिककुचभरार्तमध्याया कुङ्कुमरुचे नमस्यां शङ्करनयनामृताय रचयामः अधिकाञ्चितमणिकाञ्चना काञ्चीमधिकाञ्चि काञ्चिदद्राक्षम् अवनतजनानुकम्पाम् अनुकम्पाकूलमस्मदनुकूलां परिचितकम्पातीरं पर्वतराजन्यसुकृतसन्नाहं परगुरुकृपया वीक्षे परमशिवोत्सङ्गमङ्गलाभरणं दग्धमदनस्य शम्भोः प्रदीयसीं ब्रह्मचर्यवैदग्धीं तव देवी तरुणिमाश्री चतुरिमपाको न चक्ष मे मातः मदजलतमालपत्रा वसनितपत्रा करधृतखनित्र विहरति पुलिन्दयोषा गुञ्जाभूषा फणीन्द्रकृतवेषा अङ्के सुखिनी गीते कौतुकिनी परिसरे च गायकिनी जयसि सविधे अम्बा भैरवमण्डलिनी स्रवसि शङ्खकुण्डलिनी प्रणतजनतापवर्गा कृतरणसर्गा ससिंहसंसर्गा कामाक्षी मुदितभर्गा हतरिपुवर्गा त्वमेव सा दुर्गा श्रवणजलद्वेतण्डा समरोद्दण्डा धुतासुरशिखण्डा देवी कलितां त्रषण्डा धृतनरमुण्डा त्वमेव चामुण्डा उर्वीधरेन्द्रकन्ये दर्वीभरितेन भक्तपूरेण गुर्वीमकिञ्चनार्तिं खर्वीकुरुषे त्वमेव कामाक्षी ताडितरिपुपरिपीडना भयहरणा निपुणहलमुसला क्रोडपतिभीषणमुखी क्रीडसी जगति त्वमेव कामाक्षी जय जय जगदम्ब शिवे
जय जय कामाक्षी स्मर मदनवर्णलोला मन्मदहेला विलासमणिसाला कनकरुचिचौर्यशीला त्वमम्ब बाला कराब्जधृतमाला विमलपटी कमलकुटी पुस्तकरुद्राक्षसस्तहस्तपुटी कामाक्षी पक्ष्मलाक्षी कलितविपञ्ची विभासि वैरिञ्ची कुङ्कुमरुचिपिङ्गमश्रू पङ्किलमुण्डालिमण्डितं मातः जयति तव रूपधेयं जपपटपुस्तकवराभयकराब्जं कनकमणिकलितभूषां कलाय सकलहशीलकान्तिकलां कामाक्षी शीलये त्वां कपालशूलाभिरामकरकमलां लोहितमपुञ्जमध्ये मोहितभुवने मुदा निरीक्षन्ते वदनं तव कुचयुगलं काञ्चीसीमाञ्चकेऽपि कामाक्षी जलधिद्विगुणितहुतवः दिशा दिनेश्वरकलास्विनेयदलैः नलिनैर्महेशी गच्छसि सर्वोत्तरकरकमलदळममलं सत्कृतदेशिकचरणाः सबीजनिर्बीजयोगनिःश्रेण्या अपवर्गसौधवलभीम् आरोहन्त्य अम्बकेऽपि तव कृपया अन्तरपि बहिरपि त्वं जन्तुतत्तेरन्तकान्तकृदहन्ते चिन्तितसन्तानवतां सन्ततमपि तन्तनीषि महिमानं कळमञ्जुळवागनुमिता गळपञ्जरगतसुखग्रहौत्कण्ठ्यात् अम्बारदनाम्बरन्ते बिम्बफलं शम्बरारिणान्यस्तं जय जय जगदम्ब शिवे जय जय कामाक्षी जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे आर्याशतकं भक्त्या पठतामार्या कटाक्षेण निसरति वदनकमलाद् वाणी पीयूषधोरणी दिव्या जय जय जगदम्ब शिवे जय जय जगदम्ब शिवे जय जय कामाक्षी जय जयाद्रिसुते जय जय महेशदयिते जय जय चिद्गगनकौमुदीधारे जय जय जगदम्ब शिवे जय जय कामाक्षी। आर्याशतकं समाप्तम्।